श्रीपुरन्दरदासाष्टकं पुरे देहेऽभिमानां ये विददारविचक्षणः पुरन्दर पुरंदर ख्यातस्तं वन्दे दासयोगिनं वृद्धभूसुरवेशस्तु प्रत्यक्षो भगवान् हरिः सन्मार्गं दर्शयामासा पुरन्दरगुरुं भजे व्यासराजार्यतो दीक्षां सच्चिक्षामवलम्ब्ययः दासश्रेष्ठो भवन्नूनं पुरन्दरगुरुं भजे मध्वरायेत्यादिहृद्य पद्यैर्भक्त्याहि योस्तुवत् रघुनाथार्यः सत्पूजां पुरन्दरगुरुं भजे चतुर्लक्षादिकैर्विष्णुः परत्वं प्रत्यपादयत् सुळादिपदपदैस्त्यम् पुरन्दरगुरुं भजे व्यासराजगुरुर्यस्य भक्तिं दृष्ट्वा मुदान्वितः अस्तु वच्युद्धमानसा पुरन्दरगुरुं भजे यस्य स्मरणमात्रेण चिन्तितार्थप्रदो भवेत् नारायणो दासवर्यं पुरन्दरगुरुं भजे कृते प्रतिकृतिं कर्तुमिव स्तम्बे ह्य बन्धयत् पाण्डुरङ्गोधया सिन्धुः पुरं दरगुरुं भजे पुरं दराष्टकं पूतं ये पठन्ति सदा शुभं प्रसन्नविठ्ठलः प्रीतः परानन्दं प्रयच्छति सुजनाभीष्टदातारमनिष्ठाघनिवारणं पुरं दरगुरुं वन्दे नारायणसुसेवकम् इति श्रीपुरन्दरदासाष्टकम्